दशरथकृत राष्टकम् दशरथ उवाच कोणोऽन्तको रौद्रयमोथब्रुः कृष्णशनिःपिङ्गळमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषा गणेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्ति तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्चये कीटपतङ्गभृङ्गः पीड्यन्तीति <coughs> सर्वे विषमस्ति तेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वणानि यत्र सेनानि पुरपत्तनानि पीड्यन्ति सर्वे विषमस्ति तेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुणान्न्यैर्लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकुले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिनाम् ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहम् प्रविष्टस्तदीयवारे सनरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्ठा स्वयम्भूर्भुवनत्रयस्य त्राता हरिः संहरतेऽपि नाकी एकस्त्रिधारुग्यजसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुभान्धवैश्च पटेच्छसौख्यं भुवि भोगयुक्तम् प्राप्नोति निर्वाणपदं परं सः इति श्रीदशरथप्रोक्तम् श्री शनैश्चराष्टकम्